श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् 11अधिकशततमः सर्गः। वसिष्ठः स तदा राममुक्त्वा स राजपुरोहितः अब्रवीत् धर्मयुक्तं पुनरेव अपरं वचः। पुरुषस्य इह जातस्य भवन्ति गुरवः सदा आचार्यश्चैव काकुस्थ पिता माता च राघव। पिता हि येनं जनयति पुरुषं पुरुषर्षभः प्रज्ञां ददाति च आचार्यः तस्मात् स गुरुः उच्यते। सते अहं पितुराचार्यः तव चैव परन्तप मम त्वं वचनं कुर्वन् अतिवर्तेः सतां गतिम् इमाहीते परिषदः ज्ञातयश्च नृपाः तथा येषु तात चरन् धर्मं न अतिवर्तेः सतां गतिम्। वृद्धाया धर्मशीलाया मातुः न अर्हसि अवर्तितुम् अस्या हि वचनं कुर्वन् अतिवर्तेः सतां गतिं। भरतस्य वचः कुर्वन् याचमानस्य राघव आत्मानं न अतिवर्तेः त्वं सत्यधर्मपराक्रमम्। एवं मधुरमुक्तः स गुरुणा राघव स्वयं प्रत्युवाच सम् आसीनं वसिष्ठं पुरुषर्षभः यन्माता पितरौ वृत्तं तनये कुरुतः सदा न सुप्रतिकरं तत्तु मात्रा पित्रा च यत्कृतं यथाशक्तिप्रदानेन स्वापन आच्छादनेन च नित्यं च प्रियवादेन तथा संवर्धनेन च स हि राजा दशरथः पिता जनयिता मम आज्ञापयन् मां यत् तस्य न तन्मिथ्या भविष्यति। एवमुक्तस्तु रामेण भरतः प्रत्यनन्तरम् उवाच विपुल उरस्कः सूतं परमदुर्मनाः इह तु स्तण्डिले शीघ्रं कुशान् आस्तरसारथे आर्यं प्रति उपवेक्ष्यामि यावन्मे सम्प्रसीदति निराहारः निरालोकः धनहीनः यथा द्विजः शये पुरस्तात् शालायां यावन्मा प्रतियास्यति। सदो राममवेक्षन्तं सुमन्त्रं प्रेक्ष्य दुर्मनाः कुशोत्तरमुपस्थाप्य भूमौ एव आस्थितः स्वयं तमुवाच महातेजा रामः राजर्षिसत्तमः किं मां भरत कुर्वाणं तात प्रति उपवेक्ष्यसे। ब्राह्मणः हि एकपार्श्वेन नरान् रोद्धुमिह अर्हति न तु मूर्धाभिषिक्तानां विधिः प्रत्युपवेशने। उत्तिष्ठ नरशार्दूल हित्वा एतद्दारुणं व्रतं पुरवर्याम् इतः क्षिप्रम् अयोध्यां याहि राघव। आसीनस्तु एव भरतः पौरजानपदं जनम् उवाच सर्वतः प्रेक्ष्य किम् आर्यं न अनुशासत। ते तदा ऊचुः महात्मानं पौरजानपदा जनाः काकुस्थम् अभिजानीमः सम्यक् वदति राघवः एषः अपि हि स महाभागः पितुर्वचसि तिष्ठति अत एव न शक्ताः स्मः व्यवर्तयितुम् अञ्जसा। तेषामाज्ञाय वचनं रामः वचनमब्रवीत् एवं निबोधवचनं सुहृदां धर्मचक्षुषाम् एतच्चैव उभयं श्रुत्वा सम्यक् सम्पश्य राघव उत्तिष्ठ त्वं महाबाहो मां च स्पृश तथा उदकम्। अथ उत्थाय जलं स्पृष्ट्वा भरतः वाक्यमब्रवीत् शृण्वन्तु मे परिषदः मन्त्रिणः शृणुयुः तथा न याचे पितरं राज्यं न अनुशासामि मातरम् एवं परमधर्मज्ञं न अनुजानामि राघवम्। यदि तु अवश्यं वस्तव्यं कर्तव्यं च पितुर्वचः अहमेव निवत्स्यामि चतुर्दशवने समाः। धर्मात्मा तस्य सत्येन भ्रातुर्वाक्येन विस्मितः उवाच रामः सम्प्रेक्ष्य पौरजानपदं जनम् विक्रीतमाहितं क्रीतं यत्पित्रा जीवता मम न तल्लोपयितुं शक्यं मया वा भरतेन वा उपाधिः न मया कार्यः वनवासे जुगुप्सितः। युक्तम् उक्तं च कैकेय्या पित्रा मे सुकृतं कृतं जानामि भरतं क्षान्तं गुरुसत्कारकारिणं सर्वमेव अत्र कल्याणं सन्ति सत्यसन्धे महात्मनि अनेन धर्मशीलेन वनात् प्रत्यागतः पुनः भ्रात्रा सह भविष्यामि पृथिव्याः पतिः उत्तमः। वृतः राजा हि कैकेय्या मया तद्वचनं कृतम् अनृतात् मोचय अनेन पितरं तं महीपतिम्। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 11अधिकशततमः सर्गः। सीतारामाभ्यां नमः। 12अधिकशततमः सर्गः।
तम् अप्रतिमतेजोभ्यां भ्रातृभ्यां रोमहर्षणं विस्मिताः सङ्गमं प्रेक्ष्य समुपेता महर्षयः अन्तर्हिता मुनिगणाः स्थिताश्च परमऋषयः तौ भ्रातरौ महाभागौ काकुस्थौ प्रशशंसिरे सदार्यौ स राजपुत्रौ द्वौ धर्मज्ञौ धर्मविक्रमौ श्रुत्वा वयं हि सम्भाषाम् उभयोः स्पृहयामहे ततस्तु ऋषिगणाः क्षिप्रं दशग्रीववद ऐशिनः भरतं राजशार्दूलम् इति ऊचुः सङ्गतावचः कुले जातः महाप्राज्ञ महावृत्तमहायशः ग्राह्यं रामस्य वाक्यं ते पितरं यदि अपेक्षसे सदा अनृणम् इमं रामं वयम् इच्छामहे पितुः अनृणत्वाच्च कैकेय्याः स्वर्गं दशरथो गतः एतावदुक्त्वा वचनं गन्धर्वाः महर्षयः राजर्षयः चैव तथा सर्वे स्वां स्वां गतिं गताः ह्लादितः तेन वाक्येन शुशुभे शुभदर्शनः रामः संहृष्टवदनः तान् ऋषीन् अभ्यपूजयत् त्रस्तगात्रस्तु भरतः स वाचां सज्जमानया कृत अञ्जलिः इदं वाक्यं राघवं पुनरब्रवीत् राम धर्मम् इमं प्रेक्ष्य कुलधर्म अनुसन्ततं कर्तुमर्हसि काकुस्थ मम मातुश्च याचनं रक्षितुं सुमहद्राज्यं ये अहमेकः तु न उत्सहे पौरजानपदांश्चापि रक्तान् रञ्जयितुं तदा ज्ञातयः चापि योधाश्च मित्राणि सुहृदश्चनः त्वामेव हि प्रतीक्षन्ते पर्जन्यमिव कर्षकाः इदं राज्यं महाप्राज्ञ स्थापय प्रतिपद्य हि शक्तिमान् सहि काकुस्थ लोकस्य परिपालने एवमुक्त्वा अपतत् भ्रातुः पादयोः भरतस्तदा वृषं सम्प्रार्थयामास राघवे अतिप्रियं वदन् तम् अङ्के भ्रातरं कृत्वा रामः वचनमब्रवीत् श्यामं नलिनपत्राक्षं मत्तहंसस्वरः स्वयम् आगता त्वाम् इयं बुद्धिः स्वजा वैनयिकी चया वृषम् उत्सहसेतात रक्षितुं पृथिवीमपि अमात्यैश्च सुहृद्भिश्च बुद्धिमद्भिश्च मन्त्रिभिः सर्वकार्याणि सम्मन्त्रय महान्ति अभिकारय लक्ष्मीः चन्द्र आदपेयात् लक्ष्मीः चन्द्राथ अपेयात् वा हिमवान् वा हिमं त्यजेत् अतीयात् सागरः वेलां न प्रतिज्ञाम् अहं पितुः कामात् वा तात लोभात् वा मात्रा तुभ्यम् इदं कृतं न तन्मनसि कर्तव्यं वर्तितव्यं च मातृवत् एवं ब्रुवाणं भरतः कौसल्यासुतमब्रवीत् तेजसा आदित्यसङ्काशं प्रतिपच्चन्द्रदर्शनम् अधिरोह आर्यपदाभ्यां पादुके हेमभूषिते एते हि सर्वलोकस्य योगक्षेमं विधास्यतः सः अधिरुह्य नरव्याघ्रः पादुके अमुच्य च प्रायच्छत् सुमहातेजा भरताय महात्मने स पादुके सम्प्राप्य रामं वचनमब्रवीत् 14 हि वर्षाणि जटाजीरधरो हि अहं फलमूल अशनः वीर भवेयं रघुनन्दन तव आगमनम् आकाङ्क्षन् वसन् वै नगरात् बहिः तव पादुकयोः न्यस्य राज्यतन्त्रं परन्तप 14 हि सम्पूर्णे वर्षे अहनिरगोत्तम न द्रक्ष्यामि यदि त्वां तु प्रवेक्ष्यामि हुताशनं तथा इति च प्रतिज्ञाय तं परिष्वज्य सादरं शत्रुघ्नं च परिष्वज्य वचनं च इदमब्रवीत् मातरं रक्ष कैकेयी मारोषं कुरु तां प्रति मया च सीतया चैव शक्तो असि रघुनन्दन इत्युक्त्वा अश्रुभरीताक्षः भ्रातरं विससर्जः सपादुके ते भरतस्सु अलङ्कृते महा उज्ज्वले परिगृह्य धर्मवित् प्रदक्षिणं चैव चकार राघवं चकार चैव उत्तम नागमूर्धने अथ अनुपूर्व्यां प्रतिपूज्यतं जनं गुरुंश्च मन्त्रीन् प्रकृतिस्ततान् तथा अनुजौ व्यसर्जयत् राघववंशवर्धनः स्थितः स्वधर्मे हिमवान् इव अचलः तं मातरः बाष्पगृहीतकण्ठ्यः दुःखेन न आमन्त्रयितुं हि शेकुः स चैव मातृभिः अबाध्य सर्वाः मातृः अभिवाद्य सर्वाः स चैव मातृः अभिवाद्य सर्वाः
रुदन् कुटीं स्वां प्रविवेश रामः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 12+100तमः सर्गः। सीतारामाभ्यां नमः। 13+100तमः सर्गः। ततः शिरसि कृत्वा तु पादुके भरतः तदा आरुरोहरतं कृष्णः शत्रुघ्नसहितः तदा वसिष्ठः वामदेवश्च जाबालिश्च दृढव्रतः अग्रतः प्रययुः सर्वे मन्त्रिणः मन्त्रपूजिताः मन्दाकिनीं नदीं रम्यां प्राङ्मुखाः ते ययुः तदा प्रदक्षिणं च कुर्वाणाः चित्रकूटं महागिरिं पश्यन् धातुसहस्राणि रम्याणि विविधानि च प्रययौ तस्य पार्श्वेन स सैन्यः भरतस्तदा अधोरा चित्रकूटस्य ददर्श भरतः तदा आश्रमं यत्र स मुनिः भरद्वाजः कृत आलयः स तमाश्रममागम्य भरद्वाजस्य वीर्यवान् अवतीर्य रथात् पादौ ववन्दे कुलनन्दनः ततो हृष्टः भरद्वाजः भरतं वाक्यमब्रवीत् अपि कृत्यं कृतं तात रामेण च समागतम् एवमुक्तः स तु ततः भरद्वाजेन धीमता प्रत्युवाच भरद्वाजं भरतः धर्मवत्सलः स याच्यमानः गुरुणां मया च दृढविक्रमः राघवः परमप्रीतः वसिष्ठं वाक्यमब्रवीत् पितुः प्रतिज्ञां तामेव पालयिष्यामि तत्त्वतः 14 वर्षाणि या प्रतिज्ञा पितुर्मम एवमुक्तः महाप्राज्ञः वसिष्ठः प्रत्युवाचः वाक्यज्ञः वाक्यकुशलं राघवं वचनं महत् एते प्रयच्छ संहृष्टः पादुके हेमभूषिते अयोध्याया महाप्राज्ञ योगक्षेमकरो भव एवमुक्तः वसिष्ठेन राघवः प्राङ्मुखः स्थितः पादुके हेमविकृते मम राज्यायते ददौ निवृत्तो अहम् अनुज्ञातः रामेण सुमहात्मना अयोध्यामेव गच्छामि गृहीत्वा पादुके शुभे एतच्छ्रुत्वा शुभं वाक्यं भरतस्य महात्मनः भरद्वाजः शुभतरं मुनिः वाक्यम् उदाहरत् न एतच्चित्रं नरव्याघ्रे शीलवृत्तिविदाम्बरे यदार्यं त्वयि तिष्ठेत् तो निम्न उत्सृष्टम् इव उदकम् अनृणः सह महाबाहुः पिता दशरथस्तव यस्य त्वम् ईदृशः पुत्रः धर्मात्मा धर्मवत्सलः तं ऋषिं तो महाप्राज्ञमुक्तवाक्यं कृत अञ्जलिः आमन्त्रितुमारेभे चरणौ उपगृह्य च ततः प्रदक्षिणं कृत्वा भरद्वाजं पुनः भरतस्थो ययौ श्रीमान् अयोध्यां सहमन्त्रिभिः यानैश्च शकटैश्चैव हयैः नागैश्च सा चमूः पुनः निवृत्ता विस्तीर्णा भरतस्य अनुयायिनी ततस्ते यमुनां दिव्यां नदीं तीर्त्वा ऊर्मिमालिनीं ददृशुः तां पुनः सर्वे गंगां शिवजलां नदीं तां रम्यजलसम्पूर्णां सन्तीर्य सह बान्धवः शृङ्गवेरपुरं रम्यं प्रविवेश ससैनिकः शृङ्गवेरपुरात् भूय अयोध्यां सन्ददर्शः अयोध्यां तु तदा दृष्ट्वा पित्रा भ्रात्रा विवर्जिता भरतः दुःखसन्तप्तः सारथिं चैदमब्रवीत् सारथे पश्य विध्वस्ता अयोध्या न प्रकाशते निराकारा निरानन्दा दीना प्रतिहतस्वना इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 13+100तमः सर्गः। सीतारामाभ्यां नमः। 14+100तमः सर्गः। स्निग्धगम्भीरघोषेण स्यन्दनेन उपयान् प्रभुः अयोध्यां भरतः क्षिप्रं प्रविवेश महायशाः बिडालवुलोकचरिता आलीन नरवराणां तिमिर अभ्याहतां काळीम् अप्रकाशां निशामिव राहुशत्रोः प्रियां पत्नीं श्रिया प्रज्वलितप्रभां गृहेण अभ्युतेन एकां रोहिणीमिव पीडिताम् अल्प उष्णक्षुब्धसलिलां घर्मतप्तविहङ्गमां लीनमीनजशग्राहां कृशां गिरिनदीमिव विधूमामिव हेमाभां शिखाम् अग्नेः समुत्थितां हविः अभ्युक्षितां पश्चात् शिखां विप्रलयं गतां विध्वस्तकवचां रुग्णगजवाजीरथध्वजां हतप्रवीराम् आपन्नां चमूमिव महाहवे सपेनां सस्वनां भूत्वा सागरस्य समुत्थितां प्रशान्तमारुत उद्धूतां जलोर्मिम् इव निस्वनां त्यक्तां यज्ञायुधैः सर्वैः अभिरूपैश्च याजकैः सुत्याकाले सुनिर्वृत्ते वेदीं गतरवामिव गोष्ठमध्ये स्थिताम् आर्तां
आर्ताम् अचरन्तीं नवं तृणं गोवृषेण परित्यक्तां गवां पत्नीमिव उत्सुकां प्रभाकराद्यैः सुस्निग्धैः प्रज्वलद्भिः इव उत्तमैः वियुक्तां मणिभिः जात्यैः नवां मुक्तावलीमिव सहसा आचरितां स्थानात् महीं पुण्यक्षयात् गतां संहृतद्युतिविस्तारां तारामिव दिवश्च्युतां पुष्पनद्धां वसन्तान्ते मत्थभ्रमरशालिनीं धृतदावाग्निविप्लुष्टां क्लान्तां वनलतामिव सम्मूढनिमग्नां सर्वां संक्षिप्तविपण आपणां प्रच्छन्न शशिनक्षत्रां ध्यामिव अम्बुदरैः युतां क्षीणपानोत्तमैः भग्नैः शरावैः अभिसंवृतां हतशौण्डामिव ध्वस्तां पानभूमिम् असंस्कृतां वृक्णभूमितलां निम्नां वृक्णपात्रैः समावृताम् उपयुक्त उदकां भग्नां प्रभां निपतितामिव विपुलां विततां चैव युक्तपाशां तरस्विनां भूमौ बाणैः निष्कृतां पतितां ज्यामिव आयुधात् सहसा युद्धशौण्डेन हय आरोहेण वाहितां निगतां प्रति सैन्येन वडवामिव पातितां भरतस्तु रथस्थः सन् श्रीमान् दशरथात्मजः वाहयन्तं रथश्रेष्ठं सारथिं वाक्यमब्रवीत् किं नो खलु अद्य गम्भीरः मूर्छितः न निशाम्यते यथा पुरम् अयोध्यायां गीतवादित्र निस्वनः वारुणे मदगन्धश्च माल्यगन्धश्च मूर्छितः चन्दन अगरो गन्धश्च न प्रभाति समन्ततः यानप्रवरघोषश्च सुस्निग्धहयनिस्वनः प्रमत्तगजनादश्च महांश्च रथनिस्वनः न इदानीं श्रूयते पुर्यामस्यां रामे निवासिते चन्दन अगरो गन्धांश महार्हाश्च वनस्रजः गते रामे हि तरुणाः संतप्ता न उपभुञ्जते बहिः यात्रां न गच्छन्ति चित्रमाल्याधरा नराः न उत्सवाः सम्प्रवर्तन्ते रामशोक अर्दिते पुरे सा हि नूनं मम भ्रात्रा पुरस्य अस्य दुतिः गता न हि राजसी अयोध्या इयं स आसार इव अर्जुनीक्षपा कदा नो खलु मे भ्राता महोत्सवः इव आगतः जनयिष्यन्ति अयोध्यायां हर्षं ग्रीष्म इव अम्बुदः तरुणैः चारुवेषैश्च नरैः उन्नतगामिभिः सम्पदद्भिः अयोध्यायां न अभिभान्ति महापताः इति ब्रुवन् सारथिना दुःखिनः भरतः तदा अयोध्यां प्रविश्य एव विवेश वसतिं पितुः तेन हीनां नरेन्द्रेण सिंहहीनां गुहामिव तदा तदन्तःपुरम् उज्जितप्रभं सुरैः इव उत्कृष्टम् अभास्करं दिनं निरीक्ष्य सर्वत्र विभक्तम् आत्मवान् मुमोच बाष्पं भरतः सुदुःखितः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 14+ सर्गः। सीतारामाभ्यां नमः। 15+ सर्गः। ततो निक्षिप्य मातृस्ताः अयोध्यायां दृढव्रतः भरतः शोकसन्तप्तः गुरूनिदमत अब्रवीत् नन्दिग्रामं गमिष्यामि सर्वान् आमन्त्रये अत्र वः तत्र दुःखम् इदं सर्वं सहिष्ये राघवं विना गदश्च अहो दिवं राजा वनस्थः स गुरुर्मम रामं प्रतीचे राज्याय स हि राजा महायशाः एतत् श्रुत्वा शुभं वाक्यं भरतस्य महात्मनः अब्रुवन् मन्त्रिणः सर्वे वसिष्ठश्च पुरोहितः सुभृशं श्लाघनीयं च यदुक्तं भरतत्वया वचनं भ्रातृवात्सल्यात् अनुरूपं तवैव तत् नित्यं ते बन्धलुब्धस्य तिष्ठतो भ्रातृसौहृदे मार्गम् आर्यं प्रपन्नस्य न अनुमन्येत कः पुमान् मन्त्रिणां वचनं श्रुत्वा यथाभिलषितं प्रियं ब्रवीत् सारथिं वाक्यं रतो मे युज्यतामिति प्रहृष्टवदनः सर्वाः मातृः सम् अभिभाष्य च आरुरोह रथं श्रीमान् शत्रुघ्नेन समन्वितः आरुह्यतो रथं क्षिप्रं शत्रुघ्न भरतौ उभौ यतुः परमप्रीतौ वृत्तौ मन्त्रिपुरोहितैः अग्रतः गुरवः सर्वे वसिष्ठप्रमुखाः द्विजाः प्रयेयुः प्राङ्मुखाः सर्वे नन्दिग्रामः यथो भवेत्
बलं च तद् अनाहूतं गज अश्वरथसङ्कुलं प्रययौ भरते याते सर्वे च पुरवासिनः रतस्थः सोतो धर्मात्मा भरतः भ्रातृवत्सलः नन्दिग्रामं ययौ तूर्णं शिरसि आदाय पादुके भरतस्तु ततक्षिप्रं नन्दिग्रामं प्रविश्य सः अवतीर्य रथात्तूर्णं गुरून् इदम् अभाषत एतद् राज्यं मम भ्रात्रा दत्तं सन्न्यासमुत्तमं योगक्षेमवहे च इमे पादुके हेमभूषिते भरतशिरसा कृत्वा सन्न्यासं पादुके ततः अब्रवीत् दुःखसन्तप्तः सर्वं प्रकृतिमण्डलं छत्रं धारयत क्षिप्रम् आर्यपादौ इमौ मथौ आभ्यां राज्ये स्थितः धर्मः पादुकाभ्यां गुरोः मम भ्रात्रा तु मयि सन्न्यासः निक्षिप्तः सौहृदात् अयं तम् इमं पालयिष्यामि राघव आगमनं प्रति क्षिप्रं योजयित्वा तु राघवस्य पुनः स्वयं चरणौ तौ तु रामस्य द्रक्ष्यामि सह पादुकौ ततो निक्षिप्तभारो अहं राघवेण समागतः निवेद्य गुरवे राज्यं भजिष्ये गुरुवर्तिताम् राघवाय च सन्न्यासं दत्त्वा इमे वरपादुके राज्यं चेद् अमे च इदम् अयोध्यां च दूतपापः भवाम्यहम् अभिषिक्ते तु काकुस्ते प्रहृष्टमुदिते जने प्रीतिः मम यशश्चैव भवेत् राज्यात् चतुर्गुणम् एवं तु विलपन् दीनः भरतः समहायशाः नन्दिग्रामे अकरोद् राज्यं दुःखितः मन्त्रिभिः सह स वल्कलजटाधारी मुनिवेशधरप्रभुः नन्दिग्रामे अवसद्दीरः स सैन्यः भरतस्तदा आगमनमाकाङ्क्षन् भरतः भ्रातृवत्सलः भ्रातृवचनकारी च प्रतिज्ञापारगः तदा पादुके तु अभिषिञ्च्य अथ नन्दिग्रामे अवसत्तदा स वालव्यजनं छत्रं धारयामास स स्वयं भरतः शासनं सर्वं पादुकाभ्यां निवेदयन् ततस्तु भरतः श्रीमान् अभिषिच्य आर्यपादुके तदधीनः तदा राज्यं कारयामास सर्वदा तदा हि यत्कार्यमुपैति किञ्चित् उपायनं च उपहृतं महार्घं स पादुकाभ्यां प्रथमं निवेद्य चकार पश्चात् भरतो यथावत् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 15-अधिकशततमः सर्गः सीतारामाभ्यां नमः। 16-अधिकशततमः सर्गः प्रतियाते तु भरते वसन् रामः तदा वने लक्षयामास स उद्वेगम् अथ औत्सुक्यं तपस्विनाम् एतत्र चित्रकूटस्य पुरस्तात् तापसाश्रमे राममाश्रित्य निरताः तान् अलक्षयत् उत्सुकान् नयनैः प्रकुटुभिश्च रामं निर्दिश्य शङ्किताः अन्योन्यम् उपजल्पन्तः शनैः चक्रुः मितकथाः तेषाम् औत्सुक्यमालक्ष्य रामस्तु आत्मनि शङ्कितः कृत अञ्जलिः उवाच इदं ऋषिं कुलपतिं ततः न कश्चित् भगवन् किञ्चित् पूर्ववृत्तम् इदं मयि दृश्यते विकृतं येन विक्रियन्ते तपस्विनः प्रमादात् चरितं कच्चित् न अवरजस्य मे लक्ष्मणस्य ऋषिभिः दृष्टं न अनुरूपं महात्मनः कच्चित् शुश्रूषमाणावः शुश्रूषणपरामयी प्रमदा अभ्युचितां वृत्तिं सीता युक्तां न वर्तते अत ऋषिः जरया वृद्धः तपसा च जरां गतः वेपमान इव उवाच रामं भूतदयापरं कुतः कल्याणसत्त्वायाः कल्याण अभिरतेः तत्सदा चलनं तात वैदेह्याः तपस्विषु विशेषतः त्वन्निमित्तम् इदं तावत् तापसान् प्रतिवर्तते रक्षोभ्यः तेन संविघ्नाः कथयन्ति मितकथाः रावण अवरजः कश्चित् करः नाम इह राक्षसः उत्पाद्य तापसान् सर्वान् जनस्थान निवासिनः दृष्टश्च जितकाशी च नृशंसः पुरुष अधकः अविलप्तश्च पापश्च त्वां च तात न मृष्यते त्वं यदा प्रभृतिः हि अस्मिन् आश्रमे तात वर्तसे तदा प्रभृतिरक्षांसि विप्रकुर्वन्ति तापसान् दर्शयन्ति हि बीभत्सैः क्रूरैः भीषणकैरपि नानारूपैर्विरूपैश्च रूपैरसुखदर्शनैः अप्रशस्तैः अशुचिभिः सम्प्रयुज्य च तापसान् प्रतिघ्नन्ति अपरान् क्षिप्रम् अनार्यः पुरतस्थितान् तेषु आश्रमस्थानेषु अबुद्धम्
अवलीय च रमन्ते तापसान् तत्र नाशयन्तः अल्पचेतसः अवक्षिपन्ति स्रग्भाण्डान् अग्नि सिञ्चन्ति वारिणा कलशांश्च प्रमर्दन्ति हवने सम् उपस्थिते तैः दुरात्मभिः आविष्टान् आश्रमान् प्रजिहासवः गमनाय अन्यदेशस्य च चोदयन्ति ऋषयः अद्य मां तत्पुरा राम शारीरम् उपहिंसां तपस्विषु दर्शयन्ति हि दुष्टाः ते तच्छामः इमम् आश्रमं बहुमूलफलं चित्रम् अविदूरात् इतः वनम् अश्वस्य आश्रमम् एवं शयिष्ये स गणः पुनः करः त्वयि अपि च अयुक्तं पुरा राम प्रवर्तते सः अस्माभिः इतः गच्छ यदि बुद्धिः प्रवर्तते स कलत्रस्य सन्देहः नित्यं युक्तस्य राघव समर्थस्यापि हि सतः वासः दुःखमिह अद्यते इत्युक्तवन्तं रामः तं राजपुत्रः तपस्विनं न शशाक उत्तरैः वाक्यैः अवबद्धुं सम् उत्सुकम् अभिनन्द्य सम् अपृच्छ्य समादाय च राघवं स जगाम आश्रमं त्यक्त्वा कुलैः कुलपतिः सह राम संसाद्य ऋषिगणम् अनुगमनात् देशात् तस्मात् कुलपतिम् अभिवाद्य रामः संसाद्य ऋषिगणम् अनुगमनात् देशात् तस्मात् कुलपतिम् अभिवाद्य ऋषिं सम्यक् प्रीतैः तैः अनुमतः उपदिष्टार्थः पुण्यं वासाय स्वनिलयम् संपेदे आश्रमं ऋषिविरहितं प्रभुः क्षणमपि न जहौ स राघवं हि सततम् अनुगताः तापसाश्च आर्षचरिते धृतगुणाः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 16 सर्गः। सीतारामाभ्यां नमः। 17 सर्गः। राघवस्तु अपेयातेषु सर्वेषु अनुविचिन्तयन् न तत्र रोचयद्वासं कारणैर्बहुभिः तदा इह मे भ्रातरः दृष्टः मातरश्च सनागराः सा च मे स्मृतिः अन्वेति तान् नित्यम् अनुशोचतः स्कन्धावारनिवेशेन तेन तस्य महात्मनः हयहस्तिकरीशैः च उपमर्दः कृतो बभृशं तस्माद् अन्यत्र गच्छाम इति सञ्चिन्त्य राघवः प्रातिष्ठत् स वैदेह्या लक्ष्मणेन स सङ्गतः सः अत्रेः आश्रममासाद्य तं वन्दे महायशाः तं चापि भगवान् अत्रिः पुत्रवत् प्रत्यपद्यत स्वयम् आतिथ्यमादिश्य सर्वम् अस्य सुसत्कृतं सौमित्रिं च महाभागं सीतां च सम् असान्त्वयन् पत्रीं च ताम् अनुप्राप्तां वृद्धमामन्त्र्य सत्कृतां सान्त्वयामास धर्मज्ञः सर्वभूतहिते रतः अनसूयां महाभागां तापसीं धर्मचारिणीं प्रतिगृणीष वैदेहीम् अब्रवीद् ऋषिसत्तमः रामाय च आचक्षे तां तापसीं धर्मचारिणीं 10 वर्षाणि अनावृष्ट्या दग्धे लोके निरन्तरं यया फलमूले सृष्टे जाह्नवी च परिवर्तिता उग्रेण तपसा युक्ता नियमैश्चापि अलङ्कृता 10 वर्षसहस्राणि यया तप्तं महत्तपः अनसूया व्रतैः तात प्रत्यूहाश्च निबर्हिताः देवकार्यनिमित्तं च यया सन्त्वरमाणया दशरात्रं कृता रात्रिः सा इयं माता इवते अनग तामिमां सर्वभूतानां नमस्कार्यां तपस्विनीम् अभिगच्छतु वैदेही वृद्धामक्रोधनां सदा एवं ब्रुवाणं तं ऋषिं तथा इति उक्त्वा स राघवः सीतामालोक्य धर्मज्ञां गिदं वचनमब्रवीत् राजपुत्री श्रुतं तु एतद्मुनेः अस्य समीरितं श्रेयः अर्थमात्मनः शीघ्रमभिगच्छ तपस्विनीम् अनसूया इति या लोके कर्मभिः ख्यातिमागता तां शीघ्रम् अभिगच्छत्वम् अभिगम्यां तपस्विनीं सीता तु एतद्वचः श्रुत्वा राघवस्य यशस्विनी ताम् अत्रिपत्नीं धर्मज्ञाम् अभिचक्राम मैथिली शिथिलां वलितां वृद्धां जरा पाण्डुरमूर्धजां सततं वेपमान अङ्गीं प्रवाते कदलीमिव तां तु सीता महाभागाम् अनसूयां पतिव्रताम्
अभ्यवादयत् अव्यग्रा स्वं नाम सम् उदाहरत् अभिवाद्य च वैदेही तापसीं तां दम अन्विता तापसीं तां दम अन्विता बद्ध अञ्जलिपुटा हृष्टा पर्यपृच्छत् अरामयं ततः सीता महाभागां दृष्ट्वा तां धर्मचारिणीं सान्त्वयन्ती अब्रवीत् वृद्धा दृष्ट्या धर्मम् अवेचसे त्यक्त्वा ज्ञातिजनं सीते मानवृद्धिं च मानिनी अवरुद्धं वने रामं दृष्ट्या त्वम् अनुगच्छसि नगरस्थः वनस्थो वा शुभः वा यदि वा अशुभः यासां स्त्रीणां प्रियः भर्ता तासां लोकाः महोदयाः दुःशीलः कामवृत्तः वा धनैः वा परिवर्जितः स्त्रीणाम् आर्यस्वभावानां परमं दैवतं पतिः न अतो विशिष्टं पश्यामि बान्धवं विमृशन्ति अहम् सर्वत्र योग्यं वैदेही तपकृतम् इव अव्ययं न त्वम् एवम् अनुगच्छन्ति गणदोषात् असत्श्रियः गुणदोषम् असत्श्रियः कामवक्तव्यहृदयाः भर्तृनाथाश्चरन्ति याः प्राप्नुवन्ति अयशश्चैव धर्मभ्रंशं च मैथिली अकार्यवशमापन्नाः स्त्रियः याः खलु त्वद्विदाः तु गुणैः युक्ताः दृष्टलोकपर अवराः स्त्रियः सर्वगे चरिष्यन्ति यथा पुण्यकृतस्तथा तदेवमेतं तम् अनुव्रता सती पतिप्रदाना समय अनुवर्तिनी भव स्वभर्तुः सह धर्मचारिणी यशश्च धर्मं च ततः समाप्स्यसि इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 17+100तमः सर्गः सीतारामाभ्यां नमः 18+100तमः सर्गः सा तु एव मुक्ता वैदेही तु अनसूयया प्रतिपूज्य वचः मन्दं प्रवक्तुम् उपचक्रमे न एतदाश्चर्यमार्यायां यन्मां त्वम् अनुभाषसे विदितं तु ममापि एतद् यथा नार्याः पतिः गुरुः यद्यपि एष भवेद्भर्ता नार्यः वृत्तिवर्जितः अद्वैतम् अत्र वर्तव्यं यथा अपि एष मया भवेत् किं पुनर्यः गुणश्लाघ्यः स अनुक्रोशः जितेन्द्रियः स्थिर अनुरागः धर्मात्मा मातृवत् पितृवत् प्रियः यां वृत्तिं वर्तते रामः कौसल्यायां महाबलः तामेव नृपनारीणाम् अन्यासामपि वर्तते द्रष्टासु अपि स्त्रीषु नृपेण नृपवत्सलः मातृवत् वर्तते वीरः मानम् उत्सृज्य धर्मवित् आगच्छन्त्याश्च विजनं वनमेवं भयावहं समाहितं हि मे श्वश्रवा हृदये यत् स्थिरं मम पाणिप्रदानकाले च यत्पुरा तु अग्निसन्निधौ अनुशिष्टं यज्जनन्या मे वाक्यं तदपि मे धृतं न विस्मृतं तु मे सर्वं वाक्यैः स्वैः धर्मचारिणी पतिशुश्रूषणात् नार्याः तपः न अन्यत् विधीयते सावित्री पतिशुश्रूषां कृत्वा स्वर्गे महीयते तथा वृत्तिश्च याता त्वं पतिशुश्रूषया दिवं वरिष्ठा सर्वनारीणां येषा स दिवि देवता रोहिणी न विना चन्द्रं मुहूर्तमपि दृश्यते एवं विधाश्च प्रवराः स्त्रियः भर्तृदृढव्रताः देवलोके महीयन्ते पुण्येन स्वेन कर्मणा ततो अनसूया सम्पृष्टा श्रुत्वा उक्तं सीतया वचः शिरसा आग्राय च उवाच मैथिलीं हर्षयन्ति उत नियमैः विविधैः आप्तं तपोः हि महदस्ति मे तत्संश्रित्य बलं सीते चन्दये त्वां शुचिव्रते उपपन्नं च युक्तं च वचनं तव मैथिली प्रीता च अस्मि उचितां सीते करवाणि प्रियं च किं तस्याः तदजनं श्रुत्वा विस्मिता मन्दविस्मया कृतम् इति अब्रवीत् सीता तपोबलसमन्विता सा त्वं तु एव मुक्ता धर्मज्ञा तया प्रीतितरा अभवत् सफलं च प्रकर्षं ते हन्त सीते करोम्यहम् इदं दिव्यं वरं माल्यं वस्त्र आभरणानि च अङ्गरागं च वैदेही महार्घम् अनुलेपनं मया दत्तम् इदं सीते तव गात्राणि शोभयेत् अनुरूपम् असङ्क्लिष्टं नित्यमेव भविष्यति अङ्गरागेण दिव्येन लिप्त अङ्गीजनकात्मजे शोभयिष्यसि भर्तारं यथा श्रीः विष्णुमव्ययं सा वस्त्रम् अङ्गरागं च भूषणानि सृजः तथा
मैथिली प्रतिजग्राह प्रीतिदानं मनुत्तमं प्रतिगृह्य च तत्सीता प्रीतिदानं यशस्विनी श्लिष्टा अञ्जलिपुटा धीरा उपास्त तपोदनां तथा सीतामुपासीनाम् अनसूया दृढव्रता वचनं प्रष्टुमारेभे कथां काञ्चित् अनुप्रियां स्वयंवरे किल प्राप्ता त्वम् अनेन यशस्विना राघवेण इति मे सीते कथा श्रुतिम् उपागता तां कथां श्रोतुमिच्छामि विस्तरेण च मैथिली यथा भूतं च कार्ष्ण्येन तन्मे त्वं वक्तुमर्हसि एवमुक्ता तु सा सीता तापसीं धर्मचारिणी श्रूयतामिति च उक्त्वा वै कथयामास तां कथां मिथिलाधिपतिः वीरः जनकः नाम धर्मवित् क्षत्रकर्मणि अभिरतः न्यायतः शास्तिमेदिनी तस्य लाङ्गूलहस्तस्य कृशतः क्षेत्रमण्डलम् अहं किल उत्थिता भित्त्वा जगति नृपतेः सुधा समां दृष्ट्वा नरपतिः मुष्टिविक्षेप तत्परः पांसुकुण्ठित सर्वाङ्गे विस्मितः जनकः अभवत् अनपत्येन च स्नेहात् अङ्गमारोप्य च स्वयं मम इयं तनया इति उक्त्वा स्नेहः मयि निपातितः अन्तरिक्षे च वागुप्ता प्रीतिम् आमानुषी किल प्रतिमा मानुषी किल अन्तरिक्षे च वागुक्ता प्रतिमा मानुषी किल एवमेतत् नरपते धर्मेण तनया तव ततः प्रहृष्टः धर्मात्मा पिता मे मिथिलाधिपः अवाप्तः विपुलां वृद्धिं माम् अवाप्य नराधिपः दत्ता च अस्मि इष्टवत् देव्यैः चेष्टायै पुण्यकर्मणे तया संभाविता च अस्मि स्निग्धया मातृसौहृदात् पतिसंयोगसुलभं वयः दृष्ट्वा तु मे पिता चिन्ताम् अभ्यगमत् दीनः वित्तनाशात् इव अदनः सदृशाच्च अपकृष्टाच्च लोके कन्यापिता जनात् प्रदर्शनम् अवाप्नोति शक्रेण अपि समो भुवि तां दर्शनाम् अदूरस्तां सन्दृश्य आत्मनि पार्थिवः चिन्ता अर्णवगतः पारं न आससाद आप्लवः यथा अयो निजां हि मां ज्ञात्वा न अद्य गच्छत् स चिन्तयन् सदृशं च अभिरूपं च महीपालः पतिं मम तस्य बुद्धिः इयं जाता चिन्तयानस्य सन्ततं स्वयंवरं तनूजायाः करिष्यामि यदि धर्मतः महायज्ञे तदा तस्य वरुणेन महात्मना दत्तं धनुः वरं प्रीत्या तूणीः च अक्षय सायकौ असञ्चाल्यं मनुष्यैश्च यत्नेन अपि च गौरवात् तन्न शक्तान् नमयितुं स्वप्नेषु अपि नराधिपाः तद्धनुः प्राप्य मे पित्रा व्याहृतं सत्यवादिना समवाये नरेन्द्राणां पूर्वमामन्त्र्य पार्थिवान् इदं च धनुरुद्यम्य सज्जं यः कुरुते नरः तस्य मे दुहिता भार्या भविष्यति न संशयः तच्च दृष्ट्वा धनुश्रेष्ठं गौरवात् गिरिसन्निभम् अभिवाद्य नृपाः जग्मुः अशक्ताः तस्य तोलने सुदीर्घस्य तु कालस्य राघवः अयं महाद्युतिः विश्वामित्रेण सहितः यज्ञं द्रष्टुं समागतः लक्ष्मणेन सह भ्रात्रा रामः सत्यपराक्रमः विश्वामित्रस्तु धर्मात्मा मम पित्रा सुपूजितः प्रोवाच पितरं तत्र राघवौ रामलक्ष्मणौ सुतौ दशरथस्य इमौ धनुः दर्शनकाङ्क्षिणौ धनुर्दर्शय रामाय राजपुत्राय दैविकम् इत्युक्तः तेन विप्रेण तद्धनुः समुपानयत् तद्धनुः दर्शयामास राजपुत्राय दैविकं निमेषान्तरमात्रेण तद् आनम्य महाबलः ज्यां समारोप्य झटिति पूरयामास वीर्यवान् तेन आपूरयता वेगात् मध्ये भग्नं द्विधाब् धनुः तस्य शब्दो अभवत् भीमः पतितस्य अशनेः यथा ततो अहं तत्र रामाय पित्रा सत्य अभिसन्धिना उद्यता दातुमुद्यम्य जलभाजनम् उत्तमं दीयमानां न तु तदा प्रतिजग्राह राघवः अविज्ञाय पितुः चन्दम् अयोध्याधिपतेः प्रभोः ततः श्वशुरम् आमन्त्र्य वृद्धं दशरथं नृपं मम पित्रा तु अहं दत्तां रामाय विदितात्मने मम चैव अनुजा साध्वी ऊर्मिला शुभदर्शना भार्यार्थे लक्ष्मणस्यापि दत्ता पित्रा मम स्वयम् एवं दत्तास्मि रामाय तथा तस्मिन् स्वयंवरे अनुरक्तास्मि धर्मेण पतिं वीर्यवतां वरम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 18 अधिकशततमः सर्गः। सीतारामाभ्यां नमः।
एकोनविंशति अधिकशततमः सर्गः। अनसूया तु धर्मज्ञा श्रुत्वा तां महतीं कथां पर्यस्वजत बाहुभ्यां शिरसि आग्राह्य मैथिलीं व्यक्ता अक्षरपदं चित्रं भाषितं मधुरं त्वया यदा स्वयंवरं वृत्तं तत्सर्वं च श्रुतं मया रमेयं कथया ते तो दृढं मधुरभाषिणी रविः अस्तङ्गतः श्रीमान् उपोह्य रजनीं शुभां दिवसं परिकीर्णानाम् आहारार्थं पतत्रिणां सन्ध्याकाले निलीनानां निद्रार्थे श्रूयते ध्वनिः ये ते चापि अभिषेकार्द्रा मुनयः कलशोद्यताः सहिता उपवर्तन्ते सलिल आप्लुतवल्कलाः अग्निहोत्रे च ऋषिणा हुते च विधिपूर्वकं कपोतांग अरुणः धूमः दृश्यते पवन उद्धतः अल्पवर्णाहि तरवः घनीभूताः समन्ततः विप्रकृष्ट इन्द्रिये देशे न प्रकाशन्ति वैदिशः रजनीचरसत्त्वानि प्रचरन्ति समन्ततः तपोवनमृगाः हि एते वेदी तीर्थेषु शेरते सम्प्रवृत्ता निशासीते नक्षत्र सम अलङ्कृता ज्योत्स्ना प्रावरणः चन्द्रः दृश्यते अभ्युदितः अम्बरे गम्यतामनुजानामि रामस्य अनुचरी भव कथयन्त्या हि मधुरं त्वया अहमपि तोषिता अलङ्कुरु च तावत् त्वं प्रत्यक्षं मम मैथिली प्रीतिं जनय मे वत्से दिव्य अलङ्कारशोभिनी सा तदा समलङ्कृत्य सीतासुरसुतोपमा प्रणम्य शिरसा पादौ रामं तु अभिमुखीययौ तथा तु भूषितां सीतां ददर्श वदताम्बरः राघवः प्रतिदानेन तपस्विन्या जघर्ष च निवेदयत्ततः सर्वं सीतारामाय मैथिली प्रीतिदानं तपस्विन्या वसन आभरणस्रजा प्रहृष्टः तु अभवत् रामः लक्ष्मणश्च महारथः मैथिल्याः सत्क्रियां दृष्ट्वा मानुषेषु सुदुर्लभां ततः स शर्वरीं प्रीतः पुण्यां शशिनिभ आननाम् अर्चितः तापसैः सर्वैः उवास रघुनन्दनः तस्यां रात्र्यां व्यतीतायाम् अभिषिच्य कुत अग्निकान् आपृच्छयेतां नरव्याघ्रौ तापसान् वनगोचरान् तौ चतुः ते वनचराः तापसा धर्मचारिणः वनस्य तस्य सञ्चारं राक्षसैः समभिप्लुतं रक्षांसि पुरुष आधानि नानारूपाणि राघव वसन्ति अस्मिन् महारण्ये व्यालाश्च रुधिर अशनाः तच्छिष्टं वा प्रमत्तं वा तापसं ब्रह्मचारिणम् अदन्ति अस्मिन् महारण्ये तान् निवारय राघव एष पन्था महर्षीणां फलानि आहरतां वने अनेन तु वनं दुर्गं गन्तुं राघवते क्षमम् इति रीतः प्राञ्जलिभिः तपस्विभिः द्विजैः कृतस्वस्ति अयनः परन्तपः वनं सभार्यः प्रविवेश राघवः स लक्ष्मणः सूर्य इव अभ्रमण्डलम् इत्याशि श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 19-अधिकशततमः सर्गः। अयोध्याकाण्डं सम्पूर्णं। सीतारामाभ्यां नमः।